Radhe Krishna. Om Shri Gurubhyo Namaha. Sriman Narayaniyam Dashakam number 74. Bhagavata Madhurapuri Praveshaha. Tune Sandra. Samprapto Mathuram Dinardha Vigame Tatrantarasmin Vasan Arame Vigitashana Sahi Janair Yatah Purimīkshitum प्रापो राजपतं चिरश्रुतिधृत व्यालोककौतूहल स्त्रीपुंसोद्यदगन्यपुण्यनिकलैर् आकृष्यमाणोऽनु किम् त्वत्पादद्युतिवत्सरागसुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोतररुचो लोलाम्बवदृष्टिवत् हारिण्यस्त्वदुरस्थलीव दयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताः कचौकरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकं कञ्चित् पढीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सत्यस्तस्य करेण शीर्षमहृतास् सोऽप्याप पुण्यां गतिं भूयो वायकमेकमायदमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेद सुकृतं को वेद जीवात्मनां मालाभिस्तबकैस्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मीं च लक्ष्मीपते गुब्जामब्जविलोचनां पदि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमदतास् तस्यां मगान्तं हृदि चित्तस्तामृजुतामत प्रदयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुतनयस्तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नाद्यन्तपापा जनाः यत्किञ्चित् तदते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादि किञ्चन तथा मार्गे निबद्धाञ्जलिः नातिष्ठं भदहायदोत्यविपुलाम् आर्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् आलेपधात्र्या तया दूरात् कातरया निरीक्षितगतस्त्वं प्राविशो गोपुरम् आकोशानुमितत्वदागममहा हर्षोल्लसद्देवकी वक्षोजप्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरी महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण तत्तान्तरः स्रग्भिर्भूषितमर्चितं वरदनुर्मामेति वादात् पुरः प्रागृह्णा समरोपयः किल समाक्राङ्क्षीरभाङ्क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवान् रोमाञ्चयत् कंसस्यापि च वेपतुस्तदुदितः कोदण्डकण्डत्वयि चण्डाप्याहतरक्षिपूरुषरवैर् उत्कूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमां प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सहराधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतारकार्यगणनात् वातेश संरक्ष माम्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। राधे कृष्ण।